पङ्कजनाभाय सङ्कर्षणाय शान्ताय विश्वप्रबोधाय भूतसूक्ष्मेन्द्रियात्मने सूक्ष्माय वासुदेवाय पूर्णाय पुण्याय निर्विकाराय कर्मविस्तारकाय त्रयीपालाय त्रैलोक्यपालकाय त्रै सोमरूपाय तेजोबलाढ्याय स्वयं ज्योतिषे दुरन्ताय कर्मसाधनाय पुरा पुरुषाय यज्ञरेतसे जीवतृप्ताय पृथ्वीरूपकाय लोकाय नभसे अन्तकाय विश्वयोनये विष्णवे जिष्णवे नमोस्तु विष्णवे जिष्णवे नमोस्तु स्वर्गापवर्गसुद्वाराय सर्वरसात्मने परमहंसाय धर्मपालाय सद्धितफलरूपकाय कृष्णाय धर्मात्मने सर्वशक्तियुक्ताय घनसाङ्ख्ययोगीश्वराय हिरण्यवीर्याय रुद्राय शिष्टनाथाय दुष्टविनाशाय शून्यप्रवृत्ताय कर्मणे मृत्यवे विराक्षरीराय निखिलधर्माय वाग्विभूतये निवृत्ताय सत्पुण्यभूरिवर्चसे अखिलधर्मदेहाय च आत्मने अनिरुद्धाय निभृतात्मने नमोस्तु नमोस्तु सर्वसत्ताय देवाय सन्नियामकाय बहिरन्तरात्मने कारणात्मने समस्तार्थलिङ्गाय निर्गुणाय वेधसे जितात्मकसाधवे नमोस्तु नमोस्तु शङ्खचक्रगदापद्मकलितायतबाहुचतुष्टयं बुनु वैजयन्तीवनमालिकाकौस्तुभमनिः श्रीविराजितं बुनु नित्यानपायिनियैन इन्दिरा सुन्दरीरत्नपरिस्पन्दं बुनन्दनरितिरस्कृतनिकषोपलवक्षस्थलं बुनु उच्छ्वासनिःश्वासम्बुलञ्चलम्बुलैनवळित्रयरुचिरप्रकाशमानतलोदरम्बुनु पूर्वविनिर्गतनिखिलविश्वम्बुनुं प्रविष्टम्बुचेयुरीतिनोन्दुसलिलावर्तसन्निभगम्भीरनाभीविवरम्बुनु पङ्कज किञ्जल्कविभासितदुकूलनिबद्धकनकमेखलाकलापशोभितश्यामपृथुनितम्बबिम्बं बुनु नीलकदलीस्तम्भरुचिरोरुयुगलम्बुनु समचारुजङ्घं निम्नजानुयुगलम्बुनु पद्मपत्रभासुरपादद्वयं मदीयान्तरङ्गतमो निवारकनिर्मलचन्द्रशकलसन्निभनखं बुनु किरीटकुण्डलग्रैवेयहारकेयोरवलयमुद्रिकामणिनूपुरादिविधभूषणभूषितं बुनु निरस्तसमस्तनतजनसाध्वसंबुनु भक्तजनमनोहरं बुनु భగవద్దివ్య రూపంబు తామసనసన్మాగ ప్రదర్శకుండవైన నీవు మాకు చూపి మమ్మర్థుల స్వామీ మమ్మ కృతలంచేయము దీస్ ప్రీషియస్ వర్డ్స్ అండ్ వర్సెస్ ఆర్ టేకెన్ ఫ్రమ్ శ్రీమద్భాగవతం ఫోర్త్ స్కందం ఇన్ తెలుగు లాంగ్వేజ్ రిటన్ బై శ్రీ మహాకవి పోతన దిస్ ఈజ్ ది స్తోత్రం ప్రీచ్డ్ బై షివ్జీ టు టెన్ చిల్డ్రన్ దే ఆర్ ప్రచేత సాస్

प्राचीनबर्हि दिस् स्तोत्रम् ईस् आल्सो नेम्ड् एस् योगादेशम. ओम हरये नमः ओम हरये नमः ओम हरये नमः अस्मत् गुरुभ्यो नमः स्वस्ति